नमो नमः। अद्य भवतां पुनः समेषां ज्योतिषशास्त्राणुरागिणाम् अध्येतृवर्गाणां श्रोतृवर्गाणां पाठकवर्गाणाम् अस्याम् ईपीजी पाठशालायां हार्दिकं स्वागतम् अभिनन्दनं च वर्तते। भूमित्राणि, अद्य वयं ज्योतिषगणितविषयस्य द्वादशे पत्रे सिद्धान्ततत्त्वविवेकः इति ग्रन्थमधिकृत्य त्रयोदशे पाठे दिगंशादीनां साधनम् इति विषयमवलम्ब्य किञ्चित् पठिष्यामः। जानन्ति भवन्तः, ज्योतिषशास्त्रे विविधानां विषयाणां पल्लवनं वर्गीकरणं च वर्तते। अतः अस्य पाठस्य सन्ति कानिचन प्रमुखानि उद्देश्यानि। तत्र पाठस्यास्य अध्ययनेन छात्राणां दिगंशादीनां स्वरूपप्रतिपादने दक्षता समागमिष्यति, किञ्च दिगंशादीनां खगोलीयमानानाम् आनयने तेषां नैपुण्यमागमिष्यति, अथ च अग्रा अपमांशादीनां स्वरूपप्रतिपादनेऽपि तेषां वैशिष्ट्यं समागमिष्यति। दिगंश अग्रा अपमांशादीनां कथने तेषु दक्षता समागमिष्यति। वस्तुतः अक्षांश अपमांशयोः धनर्णत्वनिर्णयेऽपि तेषु दक्षता समागमिष्यति। खगोले विज्ञाने च दिगंशादिपदार्थानां कीदृक्स्वरूपं भवति, दिगंशादिविषये कमलाकरभट्टस्य मतं कीदृशं वर्तते, किञ्च कमलाकरभट्टेन स्वकृतौ पूर्वाचार्याणां मतानां खण्डनं कथं विहितम्, एतेषां सर्वेषां विषयाणाम् अवज्ञानं तैः सरलतया कर्तुं शक्यते। भूमित्राणि, जानन्ति भवन्तः, सिद्धान्तज्योतिषे खगोलशास्त्रे ग्रहाणाम् आकाशीयस्थितिज्ञानाय अस्माभिः चतुष्टयात्मकं नियामकपद्धतिः अस्माभिः प्रयुज्यते। तत्र तावत् नियामकपद्धतयः काः भवन्ति इति जिज्ञासा भवति। अत्र विविधानां पद्धतीनाम् आशयः अस्माभिः गृह्यते। प्रथमस्तावत् दिगंशोन्नतांशपद्धतिः, द्वितीयस्तावत् विषुवांशक्रान्त्यंशपद्धतिः, तृतीयस्तावत् होराकोणक्रान्त्यंशपद्धतिः। अतः आभिः पद्धतिभिः अस्माभिः खगोलीय रेखांश अक्षांशानां ज्ञानं सरलतया कर्तुं शक्यते। अतः अस्मिन् पाठे प्रथमतः आदौ स्वरूपविषये खगोलभगोलाभ्यां दिगंशादिक्षेत्राणां संस्थानप्रदर्शनपूर्वकं गोलबन्धोक्तविधिना उपपत्तिः संक्षेपात् उद्धृता वर्तते। तत्र दिगंशो नाम आकाशस्थग्रहस्य दिक्संबन्धिनो स्वक्षितिजवृत्तयः ये अंशाः। दिगंशाः किं भवन्ति? पूर्वापरद्युरात्रान्तः, क्षितिजे च दिगंशकाः इति गोलीयनियमात् पूर्वापर अहोरात्रवृत्तयोः क्षितिजवृत्ते यदन्तरं भवति स एव दिगंशरूपः। दृग्मण्डलगताः तद्दिगंशाः अग्रभागतराकाशविधोंशाः उन्नतांशाः भवन्ति। प्राचीचिह्नात् ग्रहगत अहोरात्रवृत्तावधि क्षितिजवृत्तीय ये अंशाः ते एव अग्रांशाः इति गोलीयसिद्धान्तः वर्तते। किञ्च नाडीभावलयोः अन्तरे क्रान्त्यंशाः भवन्ति, एवमेव स्वनिरक्षमध्ययोः अन्तरम् अक्षांशः भवति, स्वनिरक्षखमध्ययोः अन्तरम् अक्षांशतुल्यं, दिगांश अग्रांशकौ स्वक्षितिजे च क्रान्त्यंश अक्षांशौ याम्युत्तरे इति अस्माभिः प्रस्तुते अध्याये अस्य स्वरूपम् अवलोच्यते। अत्र दिगंशः अग्रा क्रान्त्यंशादीनां पदार्थानां ज्ञानार्थं दिगंश उन्नतांशाभिपद्धतिः अस्मिन् पाठे प्रयुक्ता वर्तते। आकाशस्थग्रहनक्षत्रादीनाम् आकाशे यथार्थस्थितेरवगमनार्थं दृष्टान्तस्वरूपगोलस्य परिकल्पना कृता वर्तते सिद्धान्तेषु। एवं च तद्दृष्टान्तरूपगोलस्य बन्धात्मकस्वरूपावयवानां विवेचनम् अत्र आवश्यकम्। अतः तावत् अत्र दिगंश अग्रांशकादीनां पदार्थानां सुगमावबोधार्थे प्राधान्येन अध्येतॄणां कृते अस्मिन् पाठे चर्चा विहिता वर्तते।
पाठेस्मिन् विविधानां विषयानां पारिभाषिकपदानां पल्लवनं वर्तते तत्र क्षितियं क्षितिजपदेन अस्माभिः दृश्यमानस्य धरातलस्य अवबोधनं क्रियते सामान्यतया गोलीयरीत्या खमध्या 90-अंशमितचापेन विधीयमानं वृत्तं क्षितिजवृत्तं भवति तच्च क्षितियं गर्भीयपृष्ठीयभेदात् द्विविधं भवति परन्तु क्षितिजस्य निर्मितिः खमध्यात् एव भवति क्षितिजात् ऊर्ध्वे एव समागते ग्रहे अस्माभिः तस्य दर्शनं कर्तुं शक्यते क्षितिजात् अधस्थे ग्रहे तस्य दर्शनं न भवितुमर्हति अग्रकांश इति विषये पूर्वमेव उक्तं यत् पूर्वापरवृत्ते पूर्वापरस्वस्तिका क्षितिजक्रान्तिवृत्तसम्पातस्थानं यावत् क्षितिवृत्तीयचापांशः अग्रकांशः भवति अर्थात् पूर्वापरद्विरात्रान्तः अग्रकांशतुल्यः समचिह्नवृत्तम् इत्युक्ते क्षितिजयाम्युत्तरवृत्तयोः सम्पातरूपस्थानं समस्थानद्वयं गतं भवति तस्मात् एव समस्थानात् पूर्वापरवृत्तस्य निष्पत्तिः भवति पलभा इत्युक्ते मेषादिगे सायनभागसूर्ये दिनार्धभाया पलभा भवेत्सा इत्यादिना 12 अङ्गुलशङ्को याचाया सा एव पलभा अस्माभिः उच्यते नतभागकाः अर्थात् दृगवृत्ते खमध्यात् ग्रहावधि नतांशाः भवन्ति नतांश उन्नतांशयोः सापेक्षात् एव अस्माभिः विविधानां विषयाणां ज्ञानं क्रियते अतः खमध्यात् ग्रहावधि दृगवृत्ते नतांशाः भवन्ति अक्षांशो नाम क्षितिजस्थ उत्तरसमस्थानात् उत्तरध्रुवनक्षत्रस्य उन्नतांशमानम् अक्षांशतुल्यं भवति एवं प्रकारेण अस्माभिः स्वरूपम् अवलोकितुं शक्यते यत् कस्य अपि पदार्थस्य उत वा ज्योतिषशास्त्रे दृग्गोलस्य द्विधा विभाजनं भवति एकः खगोलः अपरः भगोलः खगोले अस्माभिः विविधानां वृत्तानां यथा पूर्वापरवृत्त याम्युत्तरवृत्त क्षितिजवृत्त उद्वृत्त दिग्वृत्तादीनां वर्णनं विधीयते तथैव भगोलेपि यावत् याम्युत्तरवृत्ते नाडीवृत्तं क्रान्तिवृत्तम् इत्यादीनाम् अस्माभिः ज्ञानं विधीयते खगोलान्तर्गते अस्माभिः नतांशोन्नतांशवशात् दिगंश अग्रायाः ज्ञानं क्रियते भगोले च अक्षांशक्रान्त्योः स्थापनं विधीयते अतः गोलबन्धनम् अस्माभिः आदौ विधेयं तदनन्तरमेव अस्माभिः दिगंशादीनां ज्ञानं कर्तुं शक्यते अत एव उक्तमस्ति आचार्येण कमलाकरभटेन स्वकृतौ तत्त्वविवेके कृत्वादौ ध्रुवयष्टिमिष्टतरुजा मृज्वीं सुवृत्तां ततो यष्टीमध्यगतां विधाय शिथिलां पृथिवीमपृथिवीं बहिः बध्नीयाच्छसि सौम्यशुक्रतपना प्रेज्यार्किभानां दृढान् गोलांस्तत्परितःष्टथौ च नलिकाः समस्थौ खदृग्गोलकौ अस्मिन् श्लोके आदौ इष्टतरुजां नाम सारदरुमयीं सुवृत्तां समतलमस्तकपरिधिना वृत्तिर्वृत्ताकारदैर्घ्या च रिजिवीं सरलाग्रभागां न तु वक्रां ध्रुवयष्टिं ध्रुवाक्षशलाकां कृत्वा तत्र तस्य निर्माणं विधाय ततो यष्टिमध्यगतां नाम यत्र यष्टेः अर्धं तत्र गतां प्रोताम् अपृथिवीं नाम सूक्ष्मां पृथिवीं शिथिलां श्लथितां घूर्णनसमर्थां च विधाय विन्यस्य तत्पृथिव्याः बहिः कक्षाक्रमेण शशिसौम्यशुक्रतपनारिज्यार्किभानां नाम चन्द्रबुधशुक्रसूर्यभौमगुरुशयनक्षत्राणां गोलानां तेषां कक्षावलयानि यष्ट्या सह दृढान् बध्नीयात् अनन्तरं तत्परितः तेषां बहिः अर्थात् ग्रहकक्षावलयात् परितः समन्ततः समान्तरेण नलिकासंस्थौ नाम नक्षत्रगोलाद् उभयतो यष्टिप्रदेशावङ्गुलद्वयात्मकात् कृभागतुल्यौ नलिकयोः प्रक्षिप्य तत्स्थौ श्लथौ यथा शिथिलौ तन्नलिकाद्वयसम्बद्धौ खदृग्गोलकौ नाम वक्षमाणौ खगोलदृग्गोलौ च बध्नीयात् यथा अस्मिन् निम्नलिखिते चित्रे भवद्भिः अवलोकयितुं शक्यते यत् सर्वेषां वलयानां कथम् आविष्टं विहितमस्ति आभिः प्रक्रियाभिः अस्माभिः तस्य गोलस्य बन्धनं कर्तुं शक्यते किञ्च तदनन्तरम् अस्माभिः आधारवृत्तचतुष्कबन्धनं कर्तव्यम् किं भवतीदं विषयेऽस्मिन् कमलाकरभटेन प्रोक्तं पूर्वापरं विरचयेत् सममण्डलाख्यं याम्योत्तरं च विदिशोर्वलयद्वयं च ऊर्ध्वाध एवमिह वृत्तचतुष्कमेतत् आवेष्ट्यतिर्यगपरं क्षितिजं ददर्धे अत्र पूर्वापरमर्थात्
पूर्वपश्चित स्वस्तिकाभ्याम गतम सममंडलाख्यम नाम पूर्वापरसंगिकम वलयम तथा च याम्यत्तरम नाम दक्षिणोत्तर ध्रुवगत वलयम एवं च वलयद्वयम विदुषोः नाम आग्नेय नैऋत्य वायव्य ईशानादिभिर् दिग्गतम कोण वृत्तम अस्माभिः विरचयेत। एवं इह वृत्तचतुष्टयम् ऊर्ध्वाधस्थितेः आविष्ट्य नाम निबंधनेन एतद् आवृत्य तदर्धे अर्थात् तेषाम् उपवृत्तानाम् उपरोक्तानाम् वृत्तानाम् संपाताभ्याम् अर्धभागे अपरम् उक्तातिरिक्तम् तिर्यकवृत्तम् क्षितियम् विरचयेत् अर्थात् तस्य निर्माणम् कर्तव्यम्। एतदुक्तम् भवति यत् क्षितिजानाम् अपरितिर्यकवृत्तम् तत्स्वस्थानात् दृश्यभूगोलार्धसन्धिस्थ वृत्तानुसृताकाशगोले सूक्ष्मवृत्तानुकल्पवृत्तम् भूगर्भीयोदयास्तोपजीव्यम् निर्मातव्यम्। अत्र याम्योत्तरवृत्तम् यष्टिभागद्वयस्थानकालिकभेदनपूर्वकम् कार्यम्। यथा निम्नलिखिते चित्रे अस्माभिः अवलोकयितुम् शक्यते अस्मिन् गोले याम्योत्तरविदिगवृत्त पूर्वापरवृत्तविविधानाम् वृत्तानाम् पल्लवनमस्ति। तत्र आदौ उन्मण्डलस्य बन्धनम् कथम् कर्तव्यम् विशेषमेन आचार्यैः प्रोक्तम् यत् पूर्वापरक्षितिजसङ्गमयोर्विलग्नम् याम्ये ध्रुवे पललवैः क्षितिजादधस्थे सौम्ये कुजादुपरि चाक्षलवैर्ध्रुवे तद् उन्मण्डलम् दिनशोर्क्षयवृद्धिकारि। अत्र क्षितिजाद् अधस्थे नाम स्वक्षितिजाद् अधोभागे पललवैः नामाक्षस्याम् उन्नतितुल्यैः अंशैः याम्ये दक्षिणे ध्रुवे च कुजात् उपरि नाम क्षस्क्षित्याद् उपरि तैः एव आक्षलवैः अक्षांशतुल्यैः सौम्ये उत्तरे ध्रुवे एवं च पूर्वापरक्षतिसङ्गमयोः नाम सममण्डलक्षतिजवृत्तयोः पूर्वपश्चिमस्वस्तिकाभिधौ द्वौ सम्पातौ तयोर्विलग्नम् यत्तद्दिननिशोः अहोरात्रस्य क्षयवृद्धिकारी तस्य माने न्यूनाधिकरणे साहाय्यभूतोन्मण्डलम् नाम निरक्षश्रियम् स्यात्। अत्र एतद् उक्तं भवति यद् याम्योत्तरस्वक्षितिजसङ्गमरूपदक्षिणोत्तरतोऽन्तरतौ यौ समचिह्नौ स्तः तच्चिह्नात् उपरि उत्तरगोलार्धे अधो दक्षिणगोलार्धे अक्षांशतुल्यस्थाने याम्योत्तरवृत्ते दक्षिणोत्तरसंज्ञकध्रुवे च चिह्नयित्वा तच्चिह्नगतैव केवलं बधनीयात् यत्तु सममण्डलस्वक्षितिसम्पातरूपपूर्वापरस्वस्तिकाभिधचिह्नादपि संसक्तो भूत्वा कृत्स्नगोलं समद्विभागे विभजेत् एवं तद्वृत्तम् उन्मण्डलं वा निरक्षक्षितिसंज्ञकम् अवश्यम् एव भूयात्। तत् उन्मण्डलं स्वक्षितिसकाशात् अहोरात्रवृत्तस्य घटिकाहोरा वा माने न्यूनाधिकत्वं जनयन्ति। अतः अस्मिन् क्षेत्रे अस्माभिः तस्य स्थितिः स्पष्टतया अवलोकयितुं शक्यते। अत्र अस्माभिः यदि दृग्मण्डलस्य निवेशनं कर्तव्यं तदर्थं प्रोक्तं वर्तते यत् ऊर्ध्वाधरस्वस्तिककीलयुग्मे प्रोतं श्लथं दृग्वलयं ददन्तः कृत्वा परिभ्राम्यति तत्र तत्र नेयं ग्रहो गच्छति यत्र यत्र। अर्थात् ऊर्ध्वाधरस्वस्तिक कलियुग्मे अर्थात् ऊर्ध्वखस्वस्तिके च अधःखस्वस्तिके च अन्तः कीलद्वये कृत्वा उभयोः निवेशनं विधाय एकं श्लथं शिथिलं दृग्वलयं दृग्मण्डलं वृत्तं वा कार्यं तत्तु उपर्युक्तवलयेभ्यः किञ्चित् लघुप्रमाणकं कार्यं येन तद् वलयान्तर्गतमेव खगोलो यथा सौविध्येन भ्राम्यमाणो भवेत्। अथ यो यो ग्रहः यत्र यत्र गच्छति तत्र तत्र दृग्वलयं तेनैव प्रकारेण परिभ्राम्यतं नेयम्। खगोले स्वस्वकक्षायां यत्र यत्र यो यो ग्रहः दृश्यते तत्र तत्र दृग्वृत्तं प्रचाल्य तस्य तस्य उपरि विन्यस्येत्। एवं विन्यस्यतया तद्गोले दिगंश अग्रापमांश दृग्ज्या शङ्क्वादिकानां सौविध्येन दृष्टिपथे अस्माकं स्थितिः समायाति। यथा निम्नलिखिते क्षेत्रे अस्माभिः खस्वस्तिकानाम् एवञ्च विविधानां गोली अवयवानां स्पष्टीकरणम् अवलोकितुं शक्यते। वस्तुतः एतेषाम् अवयवानाम् एतेषां पदार्थानां गोलीयपिण्डानां नियामनं विधाय तदनन्तरम् अस्माभिः दिगंश अग्रांशयोः लक्षणविषये विचारः विधीयते। तदर्थं प्रोक्तम् आचार्येण चक्रांशकाङ्के क्षितिजाख्यवृत्ते प्राक्स्वस्तिकादृग् भौमण्डलान्तः दिगंशकाः स्वीयभुजाख्यदिक्कास्तथादिरात्रावधिकाग्रकांशाः। अथ चक्रांशकाङ्के नाम एकचक्रस्य अंशेन अङ्किते क्षितिजाख्यवृत्ते अर्थात् स्वक्षितिजसंज्ञकवृत्ते प्राक्स्वस्तिकात् नाम क्षितिजसममण्डलयोः पूर्वसङ्गमस्थलात्
दृग्भवमण्डलान्तः नाम ऊर्ध्वाधरसूत्रस्थ भूकेन्द्रग्रहगतसूत्रव्यासार्धेन उत्पन्नवृत्तान्तः अर्थात् दृग्वृत्तं यावत् स्वीयभुजाख्यदिक्काः नाम ग्रहस्य स्वकीयभुजसंज्ञकस्य या दिक् तद्दिक्काः दिगंशकाः अस्माभिः दिक्सम्बन्धिनो अंशाः ग्राह्याः तथा नाम तस्यैव क्षितिजपूर्वापरसङ्गमरूपपुरुषस्थिकात् द्विरात्रावधिकः ग्रहस्य अहोरात्रचितिसम्पादं यावत् अग्रकाशाः अग्राः चापांशाः भवन्ति अतः अस्य उपपत्तिः यदि विचार्यते तर्हि अस्माभिः क्षेत्रे अवलोकनीयं भवति अथ निम्नलिखिते क्षेत्रे अस्माभिः इयं स्थितिः अवलोकनीया अस्मिन् क्षेत्रे अस्माभिः स्वक्षितियात् आरभ्य चक्रांशकाः कल्पनीयाः तदनन्तरम् उन्मण्डलम् उभयोः वलयोः सम्पातौ क्रमेण पुरुषस्तिके पश्चिमस्वस्तिके बिन्दौ च भवतः तत एव अस्माभिः समवृत्तं तद् यत्र लग्नं स्थानद्वये कुजेति परिभाषा बलेन अस्माभिः पूर्वपश्चिमस्वस्तिकौ ज्ञेयौ अथ दक्षिणध्रुवस्थाने दक्षिणसमस्थाने उत्तरध्रुवस्थाने उत्तरसमस्थाने च याम्योत्तरवलयं वर्तते एवं प्रकारेण क्रमेण समपूर्वापरसूत्रोऽपि वर्तेते तत्सूत्रसम्पातोपरि यल्लम्बरेखा परिकल्प्यते तद् याम्योत्तरवृत्तं यत्र छिनत्ति तत्स्थानम् अस्माभिः स्वखमध्यं प्रकल्पनीयम् अत्र छेद्यकस्य आकाशे ग्रहस्थाने अस्माभिः दृश्यः ग्रहः कल्प्यः तदनन्तरं खमध्यात् ग्रहतुल्यं ग्रहोपरिगतम् एकं वृत्तं कार्यं तद्वृत्तं ग्रहस्थानादिसंलग्नं वृत्तं यच्च खमध्यगम् इति गोलिपरिभाषाबलेन तस्य संज्ञा दृगवृत्तम् इति क्रियते किम्बा खमध्यात् पूर्वापरस्वस्तिकाभ्यां गतं वृत्तं सममण्डलं लम्बरूपक्षितिजवृत्तभेदादित्वात् तत्र रव्युदयावच्छिन्नदिक्सम्पातो पूर्वस्वस्तिकम् इत्यवबोध्यम् तच्छेद्यके पुरुषस्तिक इति वर्णेन प्रदर्शितः तत्पुरुषस्तिकात् ग्रहगत दृग्वलयस्वक्षितिसम्पातावधि अस्माभिः बिन्दुपर्यन्तं यत् स्वक्षितिजस्य चापखण्डं लभ्यते तदेव तस्य ग्रहस्य दिगंशकाः स्युः एवमेव तत्पुरुषस्तिकात् एव अहोरात्रवृत्तक्षितिजवृत्तसम्पातस्थ दबिन्दुं यावत् अस्माभिः क्षितिजवृत्तीयचापखण्डमग्रांशकाः ज्ञेयाः अतः आचार्येण विषयेऽस्मिन् प्रोक्तं यद् भौमण्डलस्थग्रहगोलदिक्काश्चैवं हि याम्योत्तरमण्डलेऽपि अक्षांशकास्ते तु सदैव याम्या खमद्गदेशाद् विषुवं तु यावत् आशयः कः वर्तते पूर्वश्लोकोक्त अग्रांशकांशः भौमण्डलस्थग्रहगोलदिक्कः नाम क्रान्तिवृत्तस्थग्रहः यस्मिन् गोले अस्ति तद्गोलस्य या दिक् सैव दिक्काश्च भवन्ति एवं हि याम्योत्तरमण्डले अपि ये अक्षांशकाः ते तु खमध्यदेशात् नाम स्वखमध्यस्थानात् विषुवं नाम विषुवत्सम्पातम् अर्थात् नाडीयाम्योत्तरवृत्तयोः सम्पातं यावत् सदैव याम्या भवति अतः क्षेत्रावलोकनेन अस्माभिः ज्ञातुं शक्यते यत् अग्रांशकस्य क्षेत्रस्वरूपं स्वक्षितिजवृत्तीयचापखण्डरूपं पूर्वश्लोकोपत्तौ अस्माभिः ज्ञातं तद् अग्रगात् यदि क्रान्तिवृत्तस्थग्रहो दक्षिणगोले तिष्ठेत् तदा दक्षिणा यदि उत्तरगोले तिष्ठेत् तदा उत्तराज्ञेया अथ साम्ययुत्तर उत्तरदक्षिणगोलयोः सम्पातौ क्रमेण ऊर्ध्वाधरस्वदेशीयरेखमध्यौ भवतः तदानीं नाडीयाम्योत्तरमण्डलयोः सम्पातौ क्रमेण ऊर्ध्वाधरनिरक्षदेशीयखमध्यौ भवतः इति गोलपरिभाषया विदां सम्यक्तया स्फुटमेव अस्ति उभयोः खमध्ययोः अन्तराले तत्स्थैव याम्योत्तरवृत्ते तदीयाम्योत्तरवृत्तस्य यच्चापखण्डं तदेव अक्षांशप्रमाणम् ते अक्षांशास्तु सदैव याम्याः दक्षिणाः वा भवेयुः यतोहि समस्थान ध्रुवस्थानयोरन्तरमेव याम्योत्तरवृत्ते अक्षांशतुल्यः भवति एवं च समस्थानध्रुवस्थानाभ्यामेव नवत्यंशमितान्तरे स्वनिरक्षखामध्यापि स्तः अतो समध्रुवस्थानयोरन्तरतुल्यैव हि स्वनिरक्षखामध्ययोरन्तरं तत् अक्षांशतुल्यं ज्ञेयम् तत्र खस्वस्तिकान् निरक्षस्वस्तिकस्य दक्षिणगतत्वात् तथा ध्रुवस्थानात् स्वखमध्यस्य तद्दिक्कगतत्वात् अक्षांशस्तु सदा दक्षिणा एव कल्पिता वर्तते यथा क्षेत्रेऽस्मिन् अस्माभिः स ऊखद इति याम्युत्तरे वृत्ते निरक्षखमध्य इत्यन्तराले अस्माभिः याम्युत्तरवृत्तस्य ज्ञानं कर्तुं सरलतया शक्यते किञ्च तदेव याम्युत्तर तस्मिन्नेव वृत्ते
उभयोः अन्तराले क्षिरियोन्मण्डलयोर्मध्ये याम्युत्तरवृत्तस्य चापखण्डम् अक्षांशाः सिद्ध्यन्ति उभयोस्तुल्यत्वात् स्वखामध्यात् निरक्षखामध्यस्य दक्षिणध्रुवाभिमुखे नामितत्वात् तद् अक्षांशाः दक्षिणाः एव कल्पिताः भवन्ति अत एव अस्माभिः अस्य स्वरूपस्य उत्पत्तिः जायते तदनन्तरम् अपमांशदांशानां ज्ञानं पृच्छ्यते आचार्यैः तथा अपमांशा ग्रहगोलदिक्का नाड्याः वया स्यात् स्वदिनाश्रवृत्तम् एवं खमध्या नतभागकाः स्युः गिरात्रवृत्तावधिका अतोत्र ऐक्यं दिगैक्येन तरकं विभेदे चैवं हि तत्संस्करणप्रकारात् क्रान्त्यक्षसंस्कारमितानतांशास्तदूनखाङ्काद् द्विदलोन्नतांशाः अर्थात् नाड्याह्वयात् नाडीवृत्तात् द्विनिशाख्यवृत्तम् अहोरात्रवृत्तं यावत् अस्मिन् गोले ग्रहः वर्तते तद्दिक्काः अपमांशाः क्रान्तंशाः भवेयुः एवं खमध्यात् द्विरात्रवृत्तावधिका नाम अहोरात्रवृत्तवधिका नतभागाः नतांशमानानि स्युः अतः दिगैक्ये दिक्साम्ये तेषां योगः विभेदे अन्तर्कं च विधाय तत्संस्कारप्रमाणात् अस्माभिः क्रान्त्यक्षसंस्कारमिता क्रान्त्यंश अक्षांशयोः एकदिक्त्वे ऐक्यं दिग्भेदे अन्तरकम् अस्माभिः नतांशतुल्यं भवति तत् क्रान्त्यक्षसंस्कारेण उत्पन्नतांशाः अस्माभिः नवत्यंशेन हीनाः द्युदलोन्नतांशाः नार्धस्थानीय उन्नतांशाः भवन्ति एवं प्रकारेण यदि अस्माभिः अग्रे विचार्यते तर्हि अस्य क्षेत्रस्य अवलोकनं सरलतया कर्तुं शक्यते अनेन क्षेत्रेण सर्वेषां नाडीक्रान्तिपूर्वापरयाम्युत्तरवृत्तानाम् अवलोकनं पूर्वकं तत्र कस्य उत्पत्तिः कथं भवति इति अस्माभिः क्षेत्रविस्तारदृष्ट्या अस्माभिः कर्तुं शक्यते अतः अस्मिन् क्षेत्रे अस्माभिः सर्वेषाम् अवयवानां ज्ञानं सरलतया कर्तुं शक्यते तत्र रविभुजपदव्यवस्थायाः नियामनम् अपि अस्य दिगर्शस्य महत्त्वपूर्णः वर्तते भागः तदर्थम् आचार्येण प्रोक्तं कमलाकरेण इत्थं यदारकस्य ततो विलोमात् नोर्भुजांशाः स्वपदस्थिताः स्युः आद्यं पदं चेद् भुज एव भानुः पदे द्वितीये तु तदूनषड्भम् रसान्वितं स्यात्तु पदे तृतीये चक्राद्वितं स्याच्च पदे चतुर्थे अर्थात् यदा अर्कस्य सूर्यस्य द्युदलोन्नतांशाः स्युः ततो विलोमाद् भानुः सूर्यस्य स्वपदस्थितः भुजांशः भवेत् चेत् आद्यं पदं तदा भुज एव भुजांशतुल्यं परन्तु द्वितीये पदे तदूनं षड्भं नाम तद् भुजांशात् षडराशिहीनं कार्यं तृतीये तु रसान्वितं षडराशियुतं कार्यं चतुर्थे च चक्रच्युतम् अर्थात् द्वादशराशिभ्यामूलं कार्यम् अयमेव नियमः ग्रहलाघवकारेणापि दोस्त्रिभुवनं त्रिभूर्ध्वं विशेष्यं रसैः चक्रतोङ्काधिकं स्यात् भुजोनं त्रिभं कोटिरेकैककं तित्रिभैः स्यात् पदम् इत्यादिना प्रोक्तम् अथ अनन्तरोक्तरीत्या अस्माभिः या क्रान्तिः आनीता तस्य ज्यायाः गुणितत्रिज्यायां परमक्रान्तिज्याया भक्ते सति यल्लभ्यते तस्य चापं प्रथमपदे गतत्वात् भुक्तचापतुल्यमेव मानमायाति अतः मेषादिराशित्रयान्तर्गतो यदि सूर्यः भवति तर्हि तावान् एव रविः अतः क्रमेण ततो विलोमात् स्वपदस्थिताः भानोः भुजांशाः स्युः द्वितीये पदे यदि सूर्यः कर्कादिराशित्रयगतः भवति तदानीम् ऐषचापमेव भुजः अतः लब्धचापं षडराशिभ्यः विशोध्य तत् प्रमितिः रविः ज्ञेयः तदनन्तरं तृतीये पदे तुलादिराशिस्त्रये रविः यदा भवति तर्हि गतचापमेव भुजः अतः षडराशियुक्तः पूर्वलब्धचापमृतो रविर्भवति चतुर्थपदे च मकरादिराशित्रयगतो रविः ऐषचाप एव भुजः अतः पूर्वलब्धचापं द्वादशराशिभ्यो ऊनः सन् मध्याह्ने रविः भवति एवमेव अस्माभिः जिनाधिकक्षेत्रे छायातः पदज्ञानाय विचारः विधीयते तदर्थं प्रोक्तमस्ति यत् आद्ये पदे अपचयिनी फलभाल्पिका स्यात् अथ जिनाधिकाक्षदेशे अस्माभिः छायातः पदज्ञानविषये आचार्येण कमलाकरेण प्रोक्तं यत् आद्ये पदेपचयिनी फलभाल्पिका स्यात् छायाल्पिका भवति वृद्धिमतीद्वितीये छायाधिका भवति वृद्धिमतिद्वितीये तुर्ये पुनः क्षयवती तदल्पिका च अथ आद्ये पदे नाम प्रथमपदे फलभा अल्पिका नाम फलभातो न्यूना छाया अपचयिनी क्षयवती भवति द्वितीये पदे अल्पिका छाया वृद्धिमती नाम उत्तरोत्तरं वृद्धिमती भवति तृतीये पदे छाया वृद्धिमती फलभातः अधिका भवति तुरीये नाम चतुर्थे पदे छाया तदनल्पिका नाम फलभाधिका क्षयवती च भवति अतः अस्याः
उपपत्तिस्वरूपम् अस्माभिः एवं ज्ञातुं शक्यते यत् प्रथमं पदे उत्तरोत्तरम् उपचयक्रान्त्या सह अक्षांशविशोधनेन उत्तरोत्तरं नतांशाः न्यूनाः भवन्ति, ते अक्षांशाः न्यूना एव, अत एव अस्माभिः फलभाल्पिका छाया अपचयिनी भवति। द्वितीयपदे तु उत्तरोत्तरापचयक्रान्त्या सह अक्षांशसंस्कारेण उत्तरोत्तरं नतांशान् अधिकाः भवन्ति, तत्र तदवशतो छायापि उत्तरोत्तरं वृद्धिमती परन्तु फलभाल्पिका भवति, किञ्च नतांशाः पदान्तं यावत् अक्षांशाल्पाः स्युः। एवं तृतीये पदे उत्तरोत्तरम् उपचयक्रान्त्या सह अक्षांशसंयोजनेन उत्तरोत्तरं नतांशाः अक्षांशाधिकाः पदान्तं यदित्थं भवन्ति, तेन तत्र छाया फलभाधिका उत्तरोत्तरं वृद्धिमती च भवति। चतुर्थपदे च उत्तरोत्तरापचयीभूतक्रान्त्या सह अक्षांशयुते सति नतांशाः एव अपचयीभूताः फलाधिकाश्च जायन्ते, अतस्तत्र छाया उत्तरोत्तरं क्षीयमाना फलभा अधिका च भवति इति उपपत्तिः जायते। अथ यदि दिनाक्षाल्पदेशे अस्माभिः पदज्ञानं कर्तव्यं तत्र कश्चन विशिष्टः नियमः वर्तते। तदुक्तम् आचार्येण वृद्धिं व्रजन्ति यदि दक्षिणाग्रछाया तथापि प्रथमं पदं स्यात् हरासं प्रयान्ति मथतां विलोक्य रवेर्विजानीहि पदं द्वितीयम्। अर्थात् यदि रवेः प्रथमं पदं स्यात् तदा दक्षिणाग्रछायानां दक्षिणाभिमुखी छाया वृद्धिं व्रजति, द्वितीयपदे दक्षिणाभिमुखी छाया हरासं प्रयाति। अतः अत्र उत्पत्तिः यदि विचार्यते तर्हि चतुर्विंशात् अल्प अक्षांशे खस्वस्तिकात् उभयभागे रवेः गमनात् न पूर्वोक्तप्रकारेण अस्माकं गणसिद्धिः, अतः अक्षांशतुल्यक्रान्तेः छाया शून्या, तदल्पे तु पूर्वव्यवस्थैव ज्ञेया। अक्षांशाधिके क्रान्तेस्तु सूर्यः खमध्यात् उत्तरगतः, तत्र तु प्रथमपदे उत्तरोत्तरम् उन्नतांशवृद्धेः छाया दक्षिणमुखी भवति, एवमेव प्रकारेण वृद्धिमती सा छाया। द्वितीये तु क्रान्तेः अपचयान् नतांशस्य अपचयत्वं, तेन दक्षिणाभिमुखी छाया अपचयिनी ज्ञातव्या। एवं प्रकारेण दिगंशादीनां सर्वेषां विषयाणां पल्लवनम् अस्मिन् अध्याये सिद्धान्ततत्त्वविवेकः इति ग्रन्थमधिकृत्य विहितः। सारांशतया अस्माभिः इदं वक्तुं पार्यते यत् पाठेऽस्मिन् त्रिप्रश्नसम्बन्धिनः विविधाः विषयाः, तत्तु दिगंशस्य भवतु, अपमांशस्य भवतु, विशेषपदार्थसम्बन्धिगोलीयक्षेत्रस्य भवतु वा, सर्वेषां विषयाणां विवेचनं वर्तते। अस्मिन् पाठे ग्रहनक्षत्रादीनाम् आकाशे अवस्थितत्वज्ञानस्य इयत्ता कीदृशी भवति, किञ्च तेषां ज्ञानाय गोलीय अवयवानां निर्यानं निर्माणम् अस्माभिः कथं करणीयम् इति सरलतया ज्ञातुं शक्यते। दिगंश अग्रायाश्च क्षितिवृत्तीयं कल्पनं, किञ्च क्रान्त्यंश अक्षांशादीनां याम्युत्तरवृत्तानां परस्परम् उभयोः धरणसंस्कारेण भुजतांशयोः ज्ञानं कथं भवति, एतेषामपि ज्ञानं, दिगंश अपमांशविषयस्य ग्रहस्य दृश्यादृश्यत्वज्ञानं, समाधाने दृष्टान्तरूपगोलस्य ज्ञानं, यदा यदा नाडीक्रान्ति उन्मण्डल अहोरादिवृत्तानां कीदृशी विचित्रा स्थितिः आकाशे भवति तस्यैव दृग्गोलसंज्ञा विहिता अस्ति। अतः तद्गोलः दृग्गोलसंज्ञकः भवति, एवमेव नतांश उन्नतांश क्रान्ति अक्षांशवशात् सर्वेषां ग्रहाणां कीदृशी भिन्ना भिन्ना स्थितिः भवति, इयं सर्वापि प्रक्रिया अस्माभिः क्रान्त्यक्ष क्रान्ति अक्षांशसमांशक्षेत्रादिभिः चक्रांशचक्रे क्षितिजाख्यवृत्ते इति नियमानुसारेण तत्र अस्माभिः ज्ञातुं शक्यते। अतः सारांशतया गणितीयरीत्या अस्माभिः सर्वेषां विषयाणाम् उपजीव्यत्वेन अस्य दिग्ज्ञानस्य दिगंशज्ञानस्य वा सरलतया ज्ञानम् अस्माभिः पाठेनानेन कर्तुं शक्यते इत्युक्त्वैव विरम्यते। धन्यवादः।